सुभाभायतायाम् अश्वस्य क्रञ्जे पुरुषस्य मायौ इन्द्रय्या देवी सुभगदजना सा न आगणवर्चसा संविधाना या हस्तिनिद्वेपिनि या हिरण्ये त्रिशिरश्वेषु पुरुषेषु गोषु इन्द्रय्या देवी सुभगदजना सा न आगणवर्चसा संविधाना रथे अक्षेषु वृषभस्य वाजे वाते पर्जन्ये वरुणस्य शुष्मे इन्द्रय्या देवी सुभगजजाना सा न आगणवर्चसा संविधाना राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्व ते तेजस्वं दग्ध श्रीणामे इन्द्राय त्वौजस्व त ओजस्वं दग्ध श्रीणामे इन्द्राय त्वापयस्व ते पयस्वं दग्ध श्रीणामे इन्द्राय त्वायस्मत आयस्मन्दग् श्रेणामे तेजसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्कच्छिर अस्तु मे तेजस्वानभिष्वदः प्रत्यङ्ग तेजसा संविवृद्धि मा ओजसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्छिर अस्तु मे विश्वद प्रत्यङ्ग ओजसा संविवृद्धि मा पयोसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्छिर अस्तु मे पयस्वान् विश्वद प्रत्यङ्ग पयसा संविवृद्धि मा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिर अस्तु मे आयुष्मान् विश्वद प्रत्यङ्ग आयुषा संविवृद्धि मा इममग्न आयुषे वर्चसे कृधि प्रियगोरे त्ववरुणसोमराजन् माते भा अदिते शर्म यच्छा विश्वे देवा जनदश्चर्यथा सते आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः तासा सर्वासा रुचा
अभिषिञ्चामि वर्चसा समुद्र इवासि गम्हना सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभोः अपाय द्रवणेरसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ओर्मौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायोमघ्यतोरसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायत्वाय गृह्णामि उभावामुभोभावामिन्द्राग्ने इन्द्राग्ने वामुभोभावामिन्द्राग्ने वामिन्द्राग्ने इन्द्राग्ने वामिन्द्राग्ने आहुवध्या आहुवध्या इन्द्राग्ने वामिन्द्राग्ने आहुवध्यै इन्द्राग्ने आहुवध्या आहुवध्या इन्द्राग्ने इन्द्राग्ने आहुवध्या उभाभाहुवध्या इन्द्राग्ने इन्द्राग्ने आहुवध्या उभा इन्द्राग्ने इति इन्द्राग्ने आहुवध्या उभोभाहुवध्या आहुवध्या उभाराधा स्वराधा स उभाहुवध्या आहुवध्या उभाराधा सः उभाराधा स्वराधा स उभोभाराधा स सह राधा स उभोभाराधा स सः राधा स सह सह राधा सो राधा सह मादयध्यै मादयध्यै सह राधा सो राधा स सह मादयध्यै सह मादयध्यै मादयध्यै सह सह मादयध्यै मादयध्या इति मादयध्यै उभादातारौ दातारा बुभोभादातारा विषामिषान् दातारा बुभोभादातारा विषाम् दातारा विषामिषान् दातारौ दातारा विषाम् रायिणामिषान् दातारौ दातारा विषाम् रायिणाम् इषां रायिणां रायिणाभिषा रायिणामुभोभा रायिणाभिषाभिषा रायिणामुभा रायिणामुभोभा रायिणां रायिणामुभावाजस्य वाजस्योभा रायिणां रायिणामुभावाजस्य उभावाजस्य वाजस्योभावाजस्य सातये सातये वाजस्योभावाजस्य सातये वाजस्य सातये सातये वाजस्य वाजस्य सातये हुवे हुवे सातये वाजस्य वाजस्य सातये हुवे स
सातये हुवे हुवे सातये सातये हुवे वाम वाम हुवे सातये सातये हुवे वाम हुवे वाम वाम हुवे हुवे वाम वामिति वाम फाल्गुने मासे पूर्णायाम उत्तरक्षेन्दुपासरे गोविंद राज भगवान प्रादुराशीर महामुने श्रीयकांताय कल्याण निधये निधये थिनाप श्री वेंकट निवासाय श्रीनिवासाय मंगलम నిద్రించి పాల జల నిధి వలెని ఒత్తిక శ్రీరమణునికి ఒత్తరే పాదములు నిద్రించి పాల జల నిధి వలెని ఒత్తిక శ్రీరమణునికి ఒత్తరే పాదములు చిత్తగించి విద్యలెల్లనాదరించి బాగుగా కృపారసము పంచి పంచి వేగుదాక చిత్తగించి విద్యలెల్లనాదరించి బాగుగా కృపారసము పంచి పంచి ఏ గతి పవళించెను ఎట్ల భోగించెను ఏ కన్నుల రెప్పల వడదాగి తను తావి చాలు కొన్న ఓర్పులు చల్లి చల్లి వాళ్ళు కన్నుల రెప్పల వడదాగి తను తావి చాలు కొన్న ఓర్పులు చల్లి చల్లి నీల వర్ణ పువ్వుణము నెరపుతును అరుదుగా
सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ।